शान्तिः देवदेवोत्तम अखिलाण्डकोटि ब्रह्माण्ड नायक ऋग्वेद प्रिया ऋग्वेदमवतारय स्वरदे अन्याज्ञा वत्समुपरापयेदे हरिरन्यस्याम्बवादि स्वदावाञ्चकुरो अन्यस्यां ददृशेतु वरचाः दशेवन्द्वष्टुर्जनयन्तकरभवतन्द्रासो युवतयो विवृतम् एकमानी गौश्वयानुसञ्जनेषु विरोचमानं परिशीलयन्ति त्रीणि जाना परिभोजन्त्यस्य समुद्रैकान् दिव्यैकामप्सो पूर्वामनः प्रतिशम्पादीवानामृतोन्वजासद्विदोदावनष्टो कैमं वानिण्यमाजीकेतवत्सो मातृजोमयतस्वदामि बहुवीनाङ्गनवो अपसामुपस्थान् महान् कविर्निश्चोति स्वदावानो आविष्ट्यो वर्धते चारूरासु जन्मानामूर्ध्वस्वयाशा उपस्थे उभे त्वष्टुरविभ्यधरजायमानात् प्रतीचि सिंहम्बधीजोषयेते उभे भद्रेजोषयेते न मेने गावो नवाश्रा उपादस्कुरेवैः सदक्षाणान् दक्षोपदय बभूवान्यन्ति दक्षिणतो हविर्भिः उद्ययीयमेति सविते वाबाहू उभेसिजौ भीमञ्जन्न उच्छक्रमत्कामजदेशिमस्मान्नवामतृभ्यो वसानाजाति त्वेषं रोपं गृह्णत उत्तारयत्साम्रञ्जानः सदा नेगो वीरर्भिः कविर्वद्नं वैमनमृज्यते सा देवता दासमीति बभूव पुरते जया पर्ये निबुद्धं विरोचमानं महिषस्य दामा विश्वे विदग्ने स्वयाचो विरिक्तो नब्देवे वायुर्पायस्मान धनवान्द्रोदकणुदे गातुमूर्मिमुषप्रेणोर्मिभिरविदक्ष दीक्षा विश्वासनानि जठरे नरथवासुजदिप्रसूषु एवानो अग्ने समिधा वृधानो रेवत्पावकश्रवासे विभाहि तन्नो मित्रो वरुणो मामन्दामनेने सिन्धपृथिवी उदद्यौ देवदेवोत्तमाखिलाण्डकोटि ब्रह्माण्डनायकः श्री पद्मावती समेत श्री श्रीनिवास स्वामिनः कृष्णवेद कृष्णयजुर्वेद प्रिया कृष्णयजुर्वेदमवतारय हरिः ओम् यासिता स्वागं समच्छानि यद्धिर्वायविष्ठये दुरोणे शिनोरयगं सभाजसंयुभे हरिवीरभद्रव्यमश्रियं चराधः रेवतीर्नः सतमाद इन्द्रे सन्तु तु विवादाः सुमन्दो याभिर्मदेम रेवागम्यद्रेवतस्तोता स्याद्वावतो मघो नः वेदो हरिवश्रुतस्य हरिः ओम् देवदेवोत्तमा देवता सार्वभौमा अखिलाण्डकोटि ब्रह्माण्डनायक श्रीभूमिनीला पद्मावती समेत श्री श्रीनिवास स्वामिनः शुक्लयजुर्वेद प्रिया शुक्लयजुर्वेदमवतारय हरिः ओम् परीत्य भूतानि भूतानि परीत्य परीत्य भूतानि परीत्य परीत्य भूतानि परीत्य परीत्य भूतानि परीत्य परीत्येति परीत्य भूतानि परीत्य परीत्य भूतानि भूतानि परीत्य लोकान् लोकान् परीत्य भूतानि भूतानि परीत्य लोकान् परीत्य लोकान् लोकान् परीत्य परीत्य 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 लोकान् लोकान् परीत्य सर्वाः सर्वाः परीत्य लोकान् लोकान् परीत्य सर्वाः परीत्य सर्वाः सर्वाः परीत्य परीत्य सर्वाः प्रदिश प्रदिश सर्वाः परीत्य परीत्य सर्वाः प्रदिशः परीत्येति परीत्य सर्वाः प्रदिश प्रदिश सर्वाः सर्वाः प्रदिशो दिशो दिश प्रदिश सर्वाः सर्वाः
प्रदिशो दिशः प्रदिशो दिशो दिशः प्रदिशः प्रदिशो दिशश्च च दिशः प्रदिशः प्रदिशो दिशश्च दिशश इति प्रदिशः दिशश्च च दिशो दिशश्च चेति च उपस्थाय प्रथमजामुपस्थाय प्रथमजामृतस्य रथस्य प्रथमजामुपस्थाय प्रथमजामृतस्य उपस्थायेत्युपस्थाय प्रथमजामृतस्य रथस्य प्रथमजामुपस्थाय प्रथमजामृतस्य रथस्य प्रथमजामुपस्थाय उपस्थायेत्युपस्थाय प्रथमजामृतस्य रथस्य प्रथमजामृतस्यात्मनात्मनरथस्य प्रथमजामृतस्यात्मना प्रथमजामिति रथस्यात्मनात्मनरथस्य रथस्यात्मनात्मानमात्मानमात्मनरथस्य रथस्यात्मनात्मानम् आत्मनात्मानमात्मनात्मनात्मनात्मनात्मनात्मनात्मनात्मनमभि आत्मानमभ्यभ्यात्मानमात्मानमभिदग्गेसमभ्यात्मानमात्मानमभिदम् अभिदग्गेसमभ्यभिदं विवेश विवेशसमभ्यभिदं विवेश संविवेश विवेशदग्गेसं विवेश विवेशेति विवेश अखिलांडकोटि ब्रह्मांडनायक श्रीभूमिनीला पद्मावती समेत श्री श्रीनिवास स्वामिनः सामवेद प्रिया सामवेदमवतारय हरि रक्षस्य कृष्णोरुषास्यानो प्रणवचो विदधाजा कावेदा सायि वैश्वा पद्मावती समेत श्री श्रीनिवास स्वामिनः अथर्वणवेद प्रिया अथर्वणवेदमवतारय हरि ओम अभिभूर्यज्ञो अभिभूरग्निरभिभू सोमो अभिभूरिन्द्रः अभ्याहं विश्वाः प्रदानाय दासान्येवा विधेमाग्निहोत्र इदं हविः स्वधास्तु मित्रा वरुणा विपश्चिता प्रजावक्षरं मधुने हविन्वताम् बाधे तान्दूरं निररोधिं बराते कृतं च
मध्यसेन प्रमो मुक्तमस्मत इमं वीरमनोहर्षत्वमुगरमिन्द्रं सखायो अभिगौराजन्यं रामजितं रोजितं वज्रबाहुं जयन्तप्रवृणन्तमोजसा इन्द्रो जयाति न पराजयादातिराजो राजसुराजयाते चरकृत्य ईड्यो वन्द्यश्चोपसद्यो नमस्यो भवेयः त्वमेन्द्राजराजस्रवस्त्वम्भूरविभूतिरजनानां त्वन्दैवीर्विषो इमा विराजायुष्मच्छत्रमजरन्ते अस्तु प्राच्यादिषस्त्वमेन्द्रासिराजो नोदीतादिशो वृतरहं शत्रुहोदे यत्र यन्ति स्रोत्या